सहर्षशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहुबिम्बं सर्वतः स्पृष्ट्वा अत्यतिष्ठदशाङ्गुलं पुरुष एव देवं सर्वं यदभूतं यच भाव्यम् उतातमृतत्तो शेष्यानो जदनेनातिरहति एतावानस्य महिमातो जयंश्च पुरुषः पाद अस्य विश्वभूतानि त्रिपादस्यमृतं दिवि त्रिपादुर्ध उदित्पुरुषः पाद अस्यः भवत् पुनः तथा विश्वं व्यक्रामत् शासननशने अभि ततो विराड जायत विराज अधिपुरुषः सजात अत्यरिच्यतो पश्चाद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूतः सम्भूतं पृषदाज्यं पाशुंस्थांश्चक्रीवयव्यान् अरण्यग्राम्यश्च अजे तस्माद्यज्ञात् सर्वभूतारुचः शमानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजुस्तस्मादजायत तस्मादस्वा अजायन्त जेके च भयोदतः गावो हो जज्ञिरे तस्माजाता अजावयः तं यज्ञं वर्षि प्रक्षं पुरुषं जातमग्रतः तेन देमा अयजन्तो साध्या ऋषयश्च जे यत पुरुषं व्यदधुः कतिधा विकल्पयन् मुखं किमाशासिक्तं बाहू किमरूपाद उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः उरु तदस्यो यदस्यः पदभ्यां शूद्र अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत श्रोत्राद्वायश्चो प्राणश्चो मुखादग्निरजायत नभ्या आसीदन्तरिक्षं ग्वं शीर्ष्णो दौः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रात् तथा लकं अकल्पयन् यत पुरुषेण हविषा देवा यज्ञो मतन्वत वसन्तास्यासीद्याजं ग्रीष्मं इद्मं शरद्धविः सप्त्यास्यासन् परिधयोः स्त्रीः सप्तो समिधः कृतः देवा यदज्ञं तनन्न अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यसन् तेहनाकं महिमानः सचन्त यत्र पूर्वे सद्या सन्ति देवः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ओम्।